श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता अतद्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमा तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमामताः यत्त्वक्षरमणिद्वेक्षम् अव्यक्तं पर्युपासते सर्वत्र गमतिं त्यंचा कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रिय सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तसक्तचेतसाम् अव्यक्ता गतिर्दुखम देहवद्भिवाप्यवाणी कर्मा मई सन्स्परा अन्य नोगे नामध्या चेतसां मयि मन आदस्व मयि बुद्धि निवेशया निवशिष्यसि मयि अत ऊर्व न संशय अतचिथ सनोषि मयि स्त्रियम अभ्यास ततः मत धनंजया अभ्यास्य समझोसी मत्कर्म परमो भव मदर्धमपि कर्माणि कुर्वन् सिद्धिमवाक्ष्यसि मदैतदप्यश्रिक्तोऽसि कर्तुं मद्योगमाश्रितः परत्यागः ततः कुरु यथात्मवान् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमि सन्तुष्ट सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यो न द्वेष्टि न शोचति न कांक्षति परित्यागी भक्तिमान्यस्समे समशत्रो च मित्रे च समानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविभजितः तुल्यनिन्दास्तु तिर्मौणि सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः मे प्रियो न ये धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदानामत्परमाः भक्तास्ते जीव मे प्रिया ओम तस्तदिति श्रीमद् भगवत गीतासु उपनिषद्सु ब्रह्मा योगशास्त्रे श्री